महादेवाय नमः महेश्वराय नमः शंकराय नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च हन्त्रे च हनीयसे च नमो वृक्षेभ्यो कलिकेचेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शंकराय दन्दचूकग्स्तर्पयामि जरुवरं तर्पयामि धृतराष्ट्रमैरावतं तर्पयामि दत्तं तापसं तर्पयामि पृथुश्रवतं दूरे श्रवतं तर्पयामि ग्लावं तर्पयामि अगजं तर्पयामि क्षितिपृष्ठं तर्पयामि तक्षकं वैशालेयं तर्पयामि उपरि गवं तार्क्ष्यं तर्पयामि शिखं तर्पयामि अतिशिखं तर्पयामि अरुणाटकं तर्पयामि चक्रं तर्पयामि पिशंगं तर्पयामि अजरं महेश्वरं तर्पयामि अधे चित्रा नक्षत्रं भवति चित्रं वा एतत् कर्म यदश्वमेधस्वमृद्ध्यै नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनु ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये दूरोचने दिपो ये वासूर्यस्य रश्मिषु येषामप्सु सदकृतं तेभ्यः सर्पेभ्यो नमः या इषभो यातु धानानाञ्जे पावनस्पतिगं रनु ये बाबटेषु शेरते तेभ्यः सर्पेभ्यो नमः मामहेश्वराकृतविविधनागोपेत साम्ब सदाशिवाय नमः महामङ्गलनीराजनं समर्पयामि।